वेगवीरश्शतज्ञो सेना अजयत्साकमिन्द्राः सलिन्द्रेण जयदत्साहध्वन्युधो नरयिषो हस्तेन वृष्णाः सज्ञो सृष्टजुत्सो मवावुषुत्रधन्वा प्रदेहिताभिरस्ता भञ्जन् सेना प्रमृणो युधाजयन्नस्माकमेध्य वितारथानाम् वीरो अभिसत्पादः जाजयित्रामिन्द्ररथमादिष्ठ गोविदा जाता अनो वीरयध्वमिन्द्रज्ञो दधायो अनुसज्ञो रावध्वम् वनप्रोदनाशाला युद्धोऽस्मादिज्ञो सेना अवत प्रयुत्सो एव सेनानामभिभञ्जतीनाम् जयन्तीनाम् मरुतो यद्वज्रम् महामानसाम् भुवनच्यवानाम् घोषो देवानाम् जयताम् मुदस्थाद उत्वृत्रहन् वाजिनाम् वाजिनान् निद्रथानाम् जयताम् यन्तु घोषाः अस्माकम् वीरावुत्तरे भवन्तस्माकं देवा अवधावेषु अभिप्रेहि निर्दाहरत्पुषोगैरन्धैरामित्रात् समासादजन्ता गच्छामित्रान् प्रपद्यस्त्वमावेशाम् कश्चनोच्छीषः